दशकम् 76 उद्धवदूत्यम् गत्वा सान्दीपनिमदचतुष्षष्टिमात्रैरहोभिः सर्वज्ञस्त्वं सकमुसलिना सर्वविद्या गृहीत्वा पुत्रं नष्टं यमनिलयनादाहृदं दक्षिणार्थं दत्त्वा तस्मै निजपुरमगानादयन् पाञ्चजन्यम् स्मृत्वा स्मृत्वा पशुपसुदृश प्रेमभारप्रणुन्नाः कारुण्येन त्वमपि विवश प्राहिरोरुद्धवं तं किञ्जामुष्मै परमसुहृदे भक्तवर्याय तासां भक्त्युद्रेकं सकलभुवने दुर्लभं दर्शयिष्यन् त्वन्माहात्म्यप्रधिमपि शूनं गोकुलं प्राप्य सायम् त्वद्वार्ताभिबहु समरमयामास नन्दं यशोदाम् प्रादर्दृष्ट्वा मणिमयरथं शङ्किता पङ्कजाक्ष्यः श्रुत्वा प्राप्तं भवदनुचरं त्यक्तकार्या समीयुः दृष्ट्वा चैनं त्वदुमपमलसद्वेषभूषाभिरामम् स्मृत्वा स्मृत्वा तव विलसितान्युच्चकैस्तानि तानि रुद्धालापा कथमपि पुनर्गद्गदां वाजमूचुः सौजन्यादीन् निजपरभिधामपलिप्यलं विस्मरन्त्यः श्रीमन् किं त्वं पृदृजनकृते प्रेषितो निर्दयेन क्वासौ कान्तो नगरसुदृशां हाहरेणाधपायः अश्लेषाणाममृतवपुषो हन्तते चुम्बनानाम् उन्मादानां कुहकवचसां विस्मरेत्कान्दकावा रासक्रीडा लुलितललितं विश्लतत्केशपाशम् मन्दोद्भिन्नश्रमजलकणं लोभनीयं त्वदङ्गम् कारुण्याब्दे सकृदपि समालिङ्गितुं दर्शयेति प्रेमोन्मादात् भुवनमदन त्वत्प्रियास्त्वां विलेपुः एवं प्रायैर्विवश च वनैः आकुला गोपिकास्ताः त्वत्सन्देशैः प्रकृतिमनयत् सोदविज्ञानगर्भैः यस्ताभिर्मुदितमदिभिः त्वन्मयीभिर्वधूभिः तत्तद्वार्ता सरसमनयत् कानिचिद्वासराणि त्वत्प्रागाने सहितमनिशं सर्वदोगेककृत्यम् त्वद्वार्तैव प्रसरदिमिदः सैव चोत्स्वालपापाः अनुकृतयत्त्वन्मयं सर्वमेवं दृष्ट्वा तत्र व्यमुहदधिकं विस्मयादुद्धवोऽयम् राधाया मे प्रियतममिदं मत्प्रियैवं ब्रवीतिः त्वं किं मौनं कलयसि सखे मानिनि मत्प्रियेव सखि त्वत्प्रियो निर्जने माम् इत्थं वादै अरमयदयं त्वत्प्रियामुत्पलाक्षी एषामीद्रागन्नुपगमनं केवलं कार्यभारात् विश्लेषे विस्मरणदृढता सम्भवान् मास्तु खेदः ब्रह्मानन्दे मिलति न चिरात् सङ्गमो वा वियोगः तुल्यो वा स्यात् इति तव गिरा सोकरो निर्व्यथास्ताः एवं भक्तिः सकलभुवने नेक्षिता न श्रुता वाह किं श्रात्रौख्यै किमिह तपसा गोपिकाभ्यो नमोऽस्तु इत्यानन्दाकुलमुपगतं गोकुलादुद्धवं तं दृष्ट्वा हृष्टो गुरुपुरपदे पाहि माम् आमयौखात् सर्वत्र गोविन्दनाम संकीर्तनं गोविन्दा गोविन्दा नारायण अखिल गुरो भगवन् नमस्ते।